ವೆಂಕಟಪತೇರ್ವಿಷ್ಣು ಪರಾಂ ಪ್ರೇಯಸಿ ತದ್ವಕ್ಷಸ್ಥಲ ನಿತ್ಯವಾಸ ರಸಿಕಾಂ ತತ್ಕ್ಷಾಂತಿ ಸಂವರ್ಧಿನಿ ಪದ್ಮಾಲಂಕೃತ ಪಾಣಿ ಪಲ್ಲವಯುಗಾಂ ಪದ್ಮಾಸನಸ್ಥಾಂ ಶ್ರಿಯಂ ವಾತ್ಸಲ್ಯಾದಿ ಗುಣೋಜ್ವಲಾಂ ಭಗವತಿ ವಂದೇ ಜಗನ್ಮಾತಾ. ಕೌಶೇಯಪೀತವಸನಾಂ ಅರವಿಂದನೇತ್ರಾಂ ಪದ್ಮದ್ವಯಾಭಯವರೋದ್ಯತ ಪದ್ಮಹಸ್ತಾಂ ಉದ್ಯರ್ಚತಾರ್ಕಸದೃಶೀಂ ಪರಮಾಂಕಸಂಸ್ಥಾಂ ಧ್ಯಾಯೇದ್ವಿಧೀಶನುತಪಾದಯುಗಾಂ ಜನಿತ್ರೀಂ ಪದ್ಮಪ್ರಿಯೇ ಪದ್ಮಿನಿ ಪದ್ಮಹಸ್ತೆ ಪದ್ಮಾಲಯೇ ಪದ್ಮದಳಾಯತಾಕ್ಷಿ ವಿಶ್ವಪ್ರಿಯೇ ವಿಷ್ಣುಮನೋನುಕೂಲೆ ತ್ವತ್ಪಾದ ಪದ್ಮಂ ಮಯಿ ಸನ್ನಿಧತ್ಸ್ವ. ನಮಃ ಪದ್ಮಾವತಿ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ತಿರುಚಾನೂರು ಕ್ಷೇತ್ರ ಅತ್ಯಂತ ಪ್ರಸಿದ್ಧಿಯನ್ನು ಪಡೆದಿರತಕ್ಕಂತಹ ಕ್ಷೇತ್ರ. ಶುಕಪುರಿ ಎಂಬುದಾಗಿಯೂ ಕೂಡ ಕ್ಷೇತ್ರಕ್ಕೆ ಹೆಸರಿದೆ. ಕಲ್ಯಾಣಪುರ ಎಂಬುದಾಗಿಯೂ ಕೂಡ ಕರೆಯುತ್ತಾರೆ. ಇಂತಹ ಕ್ಷೇತ್ರದಲ್ಲಿ ಪದ್ಮ ಸರೋವರ ವಿರಾಜಿಸುತ್ತದೆ. ಸೂರ್ಯನಾರಾಯಣನ ದೇಗುಲ ಇದೆ. ಅಲ್ಲಿ ಉದ್ಭವಿಸಿರತಕ್ಕಂತಹ ಬಂಗಾರದ ಕಮಲದಲ್ಲಿ ಉದ್ಭವಿಸಿರತಕ್ಕಂತಹ ಮಹಾಲಕ್ಷ್ಮಿಯೇ ಪದ್ಮಾವತಿ ಎಂಬುದಾಗಿ ಕರೆಸಿಕೊಳ್ಳಲ್ಪಡ್ತಾಳೆ. ಆಕಾಶರಾಜನ ಮಗಳಾಗಿ ಲೋಕದಲ್ಲಿ ಪ್ರಸಿದ್ಧಿಯನ್ನು ಪಡೆದಂತಹ ಆ ತಾಯಿ ನೆಲೆಸಿದಂತಹ ಕ್ಷೇತ್ರ ತಿರುಚಾನೂರು ಕ್ಷೇತ್ರ. ಆ ಕ್ಷೇತ್ರದಿಂದ ಪ್ರತ್ಯಕ್ಷ ಪ್ರಸಾರವನ್ನು ನಾವೆಲ್ಲರೂ ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಆ ತಾಯಿಯ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಶ್ರೀನಿವಾಸ ದೇವರಿಂದ ಕೂಡಿಕೊಂಡು ನಡೀತಾ ಇರುವಂತಹದ್ದಾಗಿದೆ. ಪಾಂಚರಾತ್ರ ಆಗಮವನ್ನು ಅನುಸರಿಸುತ್ತಾ ವಿಧಿವಿಧಾನಗಳನ್ನು ಚಾಚೂ ತಪ್ಪದ ಹಾಗೆ ಅನುಸರಿಸುತ್ತಾ ಸ್ವಸ್ತಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮವನ್ನು ಅರ್ಚಕವರೇಣ್ಯರು ಆರಂಭಿಸ್ತಾ ಇದ್ದಾರೆ. ಅದರಲ್ಲಿಯೂ ಕೂಡ ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನನ ಆರಾಧನೆಯನ್ನು ಮಾಡಿ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸ್ತಾ ಇರುವಂತಹದ್ದು. ವೇದ ಪಾರಾಯಣವನ್ನು ಆರಂಭಿಸಿದ್ದಾರೆ. ವೇದ ಪಂಡಿತರು ಕೇಳುತ್ತಾ ಕಾರ್ಯಕ್ರಮವನ್ನು ವೀಕ್ಷಿಸಿ ಧನ್ಯರಾಗೋಣ. ಶುಕ್ರೇಣ ದೇವದೀಜ್ಯತೆ ಅಗ್ನೇ ಕ್ರತ್ವಾ ಕ್ರತೋ ಗುಮ್ರನೋ ಯತ್ತೇ ಪವಿತ್ರಮರ್ಚಿಷಿ ಅಗ್ನೇ ವಿದುತಮಂತರ ಬ್ರಹ್ಮದೇನ ಪುನೀಮಹೇ ಉಭಾಭ್ಯಾಂ ದೇವ ಸವಿತಃ ಪವಿತ್ರೇಣ ಸವೇನ ಚ ಇದಂ ಬ್ರಹ್ಮ ಪುನೀಮಹೇ ವೈಶ್ವದೇವಿ ಪುನತಿ ದೇವ್ಯಾಗಾತ್ ಯಸ್ಯೈ ಬಕ್ವೀ ಸ್ತನುವೋ ವೀತಪೃಷ್ಠಾಃ ಅಯಾಮದಂತಸ್ಸಧಮಾದ್ಯೇಷು ವಯಗ್ಸ್ಯಾಮಪತಯೋರಯೀಣಾಂ ವೈಶ್ವಾನರೋ ರಶ್ಮಿಭಿರ್ಮಾ ಪುನಾತೋ ವಾತಪ್ರಾಣೇನೆ ಶಿರೋಮಯೋ ಭೋಃ ಯಾವಾ ಪೃಥಿವೀ ಪಯಸಾ ಪಯೋಭಿಃ ತದಾವರೇ ಯಜ್ಞಯೇ ಮಾ ಪುನೀತಾಂ ಬೃಹದ್ಭಿಃ ಸವಿತಸ್ತ್ರಿಭಿಃ ವರಿಷ್ಠೈರ್ದೇವಮನ್ಮಭಿಃ ಅಗ್ನೇ ರಕ್ಷೈಃ ಪುನಾಹಿಮಾ येन देवा अपुनत येनापो दिव्यङ्कसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येते ऋषिभिः संभर्तकं रसं सर्वगं सपोतमश्नाति सरितं मातरिश्वना पावमानीर्य अध्येते ऋषिभिः संभर्तकं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधोदकं पावमानी स्वस्त्ययनेः सुदुघाहि वयस्वतेः ऋषिभिः संभृतो रसः ब्राह्मणे समृतकं हितं पावमानीर्तिसन्तु नः इमं लोकमथो अमं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनेः सुदुघाहि घृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणे समृतकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा येन सहस्रधारेण पावमान्यः पुनन्तु मा राजापत्यं पवित्रं सुतोद्यामकं हिरण्मयं येन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्वनीति सह मा पुनादो सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदा मोर्जयन्त्या पुनातु भोर्भुवस्सुवः तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः
ऊर्ध्वञ्जिगातु भेषजं सन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। सोमो वै वै सोमः सोमो वै सहस्रगं सहस्रं वै सहस्रं सहस्रमविन्ददविन्दत् सहस्रगं सहस्रमविन्दत् अविन्दत्तन्तमविन्ददविन्दत्तं तमिन्द्र इन्द्रस्तन्तमिन्द्रः इन्द्रोन्मन्विन्द्र इन्द्रोनो अन्वविन्ददविन्ददन्वन्वविन्दत् अविन्दत्तौ तावविन्ददविन्दत्तौ तौ यमो यमस्तौ तौ यमः यमोऽन्यागच्छन्यागच्छद्यमो यमोऽन्यागच्छत् न्यागच्छत्तौ तौ न्यागच्छन्यागच्छत्तौ न्यागच्छदिति नि आगच्छत् तावब्रवीदब्रवीत् तौ तावब्रवीत् अब्रवीदस्त्वस्त्वब्रवीदब्रवीदस्तु अस्तु मे अस्तु मे मे अस्तु अस्तु मे नेत्रात्र मे मेत्र अत्राप्यप्यत्रात्रापि अपीतीत्यप्यपीति इत्यस्त्वस्त्वितीत्यस्तु अस्तु हि अस्त्वस्तु हि हि इति हि इति यब्रूतामब्रूतामितीत्यब्रूताम् अब्रोताम् अब्रोताम्
सः स यमो यमः स यमः यमयेकस्यामेकस्यां यमो यमयेकस्या एकस्यां वीर्यं वीर्यमेकस्यामेकस्यां वीर्यं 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 परि परि वीर्यं वीर्यं परि पर्यपश्यदपश्यत् परिपर्यपश्यत् अपश्यद्पश्यद् इयं वै वा इयमियं वै सहस्रस्य सहस्रस्यास्य सहस्रस्य वीर्यं वीर्यगं सहस्रस्य सहस्रस्य वीर्यं वीर्यं बिभर्ति बिभर्ति वीर्यं वीर्यं बिभर्ति बिभर्ति इति बिभर्ति बिभर्ति तितौ ताविति तितौ तावब्रवीदब्रवीत् तौ तावब्रवीद अब्रवीदियमियमब्रवीद अब्रवीदियम् इयं मम ममेयमियं मम ममास्त्वस्तु मम ममास्तु अस्त्वेतदेतदस्त्वस्त्वेतदे युवयोरेतदेतद्युवयोरिति युवयोरिति ताविति तितौ तावब्रूतामब्रूतान् तौ तावब्रूताम् ब्रूतागं सर्वे सर्वे ब्रूतामब्रूतागं सर्वे सर्वे वै वै सर्वे सर्वे वै वा एतदेतद् वै वा एतदेतस्यामेतस्यामेतदेतस्यां वीर्यं वीर्यमेतस्यामेतस्यां वीर्यं परि परि वीर्यं वीर्यं परि परिपश्यामः पश्यामः परिपश्यामः पश्यामोगं शमगं शं पश्यामः पश्यामोगं शम् अगं समागं समगं समा आहरामहै हरामः आहरामहै हरामः इति हरामः हरामः इति इति तस्यान्तस्यामिति तस्यां तस्यामगं शमगं सन्तस्यान्तस्यामगं अगं शमागं शमगं क्षमा आहरन्ताहरन्ताहरन्ता हरन्ततान्तामहरन्ता तामप्स्वप्सुतान्तामप्सु अप्सु प्रप्राप्स्वप्सु अप्स्विद्यपुसु प्रावेशयन्नवेशयन् प्रावेशयन् अवेशयन् सोमाय सोमायावेशयन्नवेशयन् सोमाय सोमायो देह्युदेहि सोमाय सोमायो देहि उदेहीतीत्युदेह्युदेहीति विद्युतेहि दिशा सारोहिणी रोहिणी सा रोहिणी पिङ्गला पिङ्गला रोहिणी रोहिणी पिङ्गला पिङ्गलैकहायन्येकहायने पिङ्गला पिङ्गलैकहायने एकहायने रूपकं रूपमेकहायन्येकहायने रूपम् एकहायनेत्येकहायने रूपं कृत्वा कृत्वा रूपकं रूपं कृत्वा कृत्वा त्रयस्त्रिगं शता त्रयस्त्रिगं शता कृत्वा कृत्वा त्रयस्त्रिगं शता त्रयस्त्रिगं सदा च त्रयस्त्रिगं सदा त्रयस्त्रिगं सदा च त्रिगं शतेति त्रयः त्रिगं शता त्रिभिश्च त्रिभिः त्रिभिश्च त्रिभिरेदे त्रिभिः शतैश्च च शतैः शतैः सह सदैः सह सहोदैदुदैत् सह सहोदैत् तस्मादुदैदुदैत् तस्माद् अयेत तस्मात् रोहिण्या रोहिण्या तस्मात् रोहिण्या रोहिण्या पिङ्गलया पिङ्गलया रोहिण्या रोहिण्या पिङ्गलया गायन्या पिङ्गलया पिङ्गलयैकहायन्या एकहायन्या सोमं सोममेकहायन्यैकहायन्या सोमम् एकहायन्या सोमगं सोममेकहायन्यैकहायन्या सोमम् एकहायन्येत्येकहायन्या सोमं क्रीणाति क्रीणाति सोमगं सोमं क्रीणाति क्रीणाति त्रयस्त्रिगं सदा सोमं क्रीणीयात् क्रीणीयात् सोमगं सोमं क्रीणीयात् क्रीणीयाद्यो यः क्रीणीयाद्यः एवमेव यो य एवं विद्वान् विद्वानेवमेवं विद्वान् रोहिण्या रोहिण्या विद्वान् विद्वान् रोहिण्या रोहिण्या पिङ्गलया पिङ्गलया रोहिण्या रोहिण्या पिङ्गलया पिङ्गलयैकहायन्यैकहायन्या पिङ्गलया पिङ्गलयैकहायन्या एकहायन्या सोमकं सोममेकहायन्यैकहायन्या सोमम् एकहायन्येत्येकहायन्या क्रीणाति क्रीणाति सोमकं सोमं क्रीणाति क्रीणाति त्रयस्त्रिगं शता त्रयस्त्रिगं शता क्रीणाति क्रीणाति त्रयस्त्रिगं शता त्रयस्त्रिगं सदा च त्रयस्त्रिगं सदा त्रयस्त्रिगं सदा च त्रिगं शतेति त्रयः त्रिगं शता चैवैव च चैव एवास्या आस्यैवैवास्या अस्य त्रिभिस्त्रिभिरस्यास्य त्रिभिः त्रिभिश्च त्रिभिस्त्रिभिश्च त्रिभिरिति त्रिभिः
शतैः शतैश्च शतैः सदैः सोमः सोमः सदैः सदैः सोमः क्रीतः क्रीतः सोमः सोमः क्रीतः क्रीतो भवति भवति क्रीतः क्रीतो भवति सुक्रीतेन सुक्रीतेन भवति भवति सुक्रीतेन सुक्रीतेन यजते यजते सुक्रीतेन सुक्रीतेन यजते सुक्रीतेनेति सुक्रीतेन यजते तान् तान् यजते यजते तान् अप्सु प्रप्राप्सुप्राप् विद्यपूसो प्रावेशयन्नवेशयन् प्रप्रावेशयन् अवेशयन्निन्द्रायेन्द्रायावेशयन्नवेशयन्निन्द्राय इन्द्रायो देह्युदेहीन्द्रायेन्द्रायो देहि उदेहीतीत्युदेह्युदेहीति उदेहीत्युदो यहि सेति सा रोहिणी रोहिणी सा रोहिणी रोहिणी लक्ष्मणा लक्ष्मणा रोहिणी रोहिणी लक्ष्मणा बष्ठौ हि लक्ष्मणा लक्ष्मणा बष्ठौ हि पष्ठौ हि वार्त्रघ्नि वार्त्रघ्नि पष्ठौ हि वार्त्रघ्नि रोपगं रोपं वार्त्रघ्नि वार्त्रघ्नि रोप वार्त्रघ्नीति वार्त्रघ्नि रोपं कृत्वा कृत्वा रोपगं रोपं कृत्वा त्रयस्त्रिगं शता कृत्वा कृत्वा त्रयस्त्रिगं शता सदा च त्रयस्त्रिगं सदा त्रयस्त्रिगं सदा च त्रयस्त्रिगं शतेति त्रयः त्रिगं शता त्रिभिस्त्रिभिश्च च त्रिभिः च त्रिभिस्त्रिभिश्च त्रिभिरिति त्रिभिः शतैश्च च शतैः सह सह सदैः सदैः सह सहोदैदुदैत् सह सहोदैत् तस्मादुदैदुदैत् तस्मात् उदैदित्युत ऐत् रोहिणी गं रोहिणी तस्मात् रोहिणी रोहिणी लक्ष्मणान् लक्ष्मणागं रोहिणी गं रोहिणी लक्ष्मणा लक्ष्मणां बष्ठौ हीं लक्ष्मणागं लक्ष्मणां बष्ठौ हीं वार्त्रघ्नीं वार्त्रघ्नीं पष्ठौ हीं वार्त्रघ्नीं दद्यात् दद्यात् वार्त्रघ्नीं दद्यात् वार्त्रघ्नीमिति वार्त्रघ्नी यो यो दद्यात् दद्याद्यः एवमेव यो य एवम् विद्वान् विद्वान् एवमेवं विद्वान् रोहिणी गं रोहिणीं विद्वान् रोहिणी रोहिणीं लक्ष्मणान् लक्ष्मणागं रोहिणीं लक्ष्मणां पष्ठौ हीं लक्ष्मणां पष्ठौ हीं वार्त्रघ्नीं बष्ठौ हीं वार्त्रघ्नीं ददाति वार्त्रघ्नीं ददाति वार्त्रघ्नीमिति वार्त्रघ्नीं ददाति त्रयस्त्रिगं शत्रयस्त्रिगं शत् ददाति त्रयस्त्रिगं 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 शदिति त्रयः त्रिगं शत चैवैव च चैवास्यैवैवास्या त्रीणि त्रीणि अस्यास्य त्रीणि च त्रीणि च शतानि शतानि च शतानि शतानि सा दत्ता सा दत्ता भवति दत्ता भवति तां भवति ताम् अप्स्वप्सुतान्तमप्सु प्रप्राप्सु प्रावेशयन्नवेशयन् प्रप्रावेशयन् अवेशयन् यमाय वेशयन्नवेशयन् यमाय यमायो देह्युदेहि यमाय यमायो देहि देहीतीत्युदेह्युदेहीति देहीत्युतो येहि सेतीति सा जरति सा जरति मूर्खा जरति मूर्खा तज्जघन्या मूर्खा तज्जघन्या रूपकं रूपं तज्जघन्या रूपं जघन्येति जघन्या रूपं कृत्वा रूपकं रूपं कृत्वा त्रयस्त्रिगं सदा कृत्वा त्रयस्त्रिगं सदा त्रयस्त्रिगं शता च त्रयस्त्रिगं शता त्रयस्त्रिगं शता च त्रयस्त्रिगं शतेति त्रयः त्रिगं सदा चैव छत्रिभिस्त्रिभिश्च छत्रिभिः त्रिभिश्च त्रिभिः सतैश्च च सतैः सह शतैः सह सहोदैदुदैत् सह सहोदैत् तस्मादुदैदुदैत् तस्मात् उदैदित्युत ऐद जरतीन् तस्माज्जरतीन् जरतीं मूर्खान् जरतीं मूर्खान् तज्जघन्यां मूर्खान् तज्जघन्याम् घन्यामनुस्तरणीं तज्जघन्यामनुस्तरणीमिति तत् जघन्यामुस्तरणीं कुर्वेदानुस्तरणीमनुस्तरणीं कुर्वेदारणीमित्यनुस्तरणी यो यः
कुर्वीत कुर्वीतयः य एवमेवं यो य एवम् एवं विद्वान् विद्वान् एवमेवं विद्वान् जरतीं जरतीं विद्वान् विद्वान् जरति जरतीं मूर्खां मूर्खान् जरतीं जरतीं मूर्खान् मूर्खान् तज्जघन्यान् तज्जघन्यां मूर्खां मूर्खान् तज्जघन्यां तज्जघन्यामनुस्तरणीं तज्जघन्यान् तज्जघन्यामनुस्तरणीं जघन्यामिति तत् जघन्याम् अनुस्तरणीं कुरुते कुरुते अनुस्तरणीमनुस्तरणीं कुरुते स्तरणीमित्यनुस्तरणे कुरुते त्रयस्त्रिगं सत्त्रयस्त्रिगं सत् कुरुते कुरुते त्रयस्त्रिगं सते त्रयस्त्रिगं षट् त्रयस्त्रिगं षट् त्रयस्त्रिगं षट् त्रयस्त्रिगं सदिति त्रयः त्रिगं सते चैवैव च चैव एवास्यास्यैवैवास्या अस्य त्रीणि त्रीण्यस्यास्य त्रीणि त्रीणि च त्रीणि त्रीणि च शतानि शतानि च शतानि शतानि सा सा शतानि शतानि सा सामुष्मिन्नमुष्मिन् सा सामुष्मिन् अमुष्मिन् लोके लोके मुष्मिन् नमुष्मिन् लोके लोके तस्मात् तस्मात् लोके लोके तस्मात् लोके भवति भवति लोके लोके भवति भवति वाग् वाग् भवति भवति वाग् वागेवैव वाग् वागेव सहस्रतमे सहस्रतम्येवैव सहस्रतमे सहस्रतमे तस्मात् तस्मात् सहस्रतमे सहस्रतमे तस्मात् तमीति सहस्रतमे तस्मात् वरोवरस्तस्मात् तस्मात् वरः देयो देयो वरो वरो देयः देयस्सा सा देयो देयस्सा साहि सा साहि वरो वरो हि वरः वरः सहस्रगं सहस्रं वरो वरः सहस्रं सहस्रमस्यास्य सहस्रगं सहस्रमस्य यसा सास्या अस्य सा दत्ता दत्ता सा दत्ता भवति भवति दत्ता दत्ता भवति तस्मात् तस्मात् भवति भवति तस्मात् तस्माद्वरो वरस्तस्मात् तस्माद्वरः वरो देयो देयो वरो वरो देयः देयस्सा सा देयो वरो न प्रतिगृह्य प्रतिगृह्यो न प्रतिगृह्यः प्रतिगृह्य सा सा प्रतिगृह्य प्रतिगृह्य सा इति प्रतिगृह्यः हि सा सा हि वरो वरो हि वरः वरः सहस्रगं सहस्रं वरो वरः सहस्रं सहस्रमस्यास्य सहस्रगं सहस्रमस्यास्य प्रतिगृहीतं प्रतिगृहीतमस्यास्य प्रतिगृहीतं भवति भवति प्रतिगृहीतं प्रतिगृहीतं प्रतिगृहीतमिति प्रतिगृहीतं भवतीयमियं भवति भवतीयम् इयं वरो वर इयमियं वरः इति वरो वर इति ब्रूयात् ब्रूयादिति ब्रूयात् ब्रूयादथाथ ब्रूयात् ब्रूयादथा अन्यामन्यामथाथान्यां ब्रूयात् ब्रूयादन्यामन्यां ब्रूयात् यमियं ब्रूयात् ब्रूयादियं मम ममेयमियं मम ममेति मम ममेति इति तथा तथेति तथा आस्यास्य तथा तथा आस्यात् तत्तदस्यास्य तत् सहस्रगं सहस्रं तत्तत् सहस्रं सहस्रमप्रतिगृहीतमप्रतिगृहीतगं सहस्रगं सहस्रमप्रतिगृहीतं प्रतिगृहीतं भवति भवत्यप्रतिगृहीतमप्रतिगृहीतं भवति प्रतिगृहीतमित्यप्रतिगृहीतं भवत्युभयतयेन्युभयतयेनि भवति भवत्युभयतये भयत एनी स्यात् स्यादुभयत एन्युभयत एनी स्यात् नेत्युभयतः येनि तत्तत् स्यात् स्यात् तत् राहुराहुस्तत्तदाहुरन्यत आहुरन्यत एन्यन्यत एन्याहुराहुरन्यत एनी स्यात् स्यादन्यत येन्यन्यत एनि स्यात् अन्यत एनीत्यन्यतः एनी स्यात् सहस्रगं सहस्रज्ञ स्यात् स्यात् सहस्रं सहस्रं परस्तात् परस्तात् सहस्रगं सहस्रं परस्तात् तमेतं परस्तात् परस्तादेतं येतमितीत्येतमेतमिति येति यैवैव यायैव वरोवर एवैव वरः कल्याणी कल्याणी वरोवरः कल्याणी कल्याणी रूपसमृद्धा रूपसमृद्धा कल्याणी कल्याणी रूपसमृद्धा रूपसमृद्धा सा सा रूपसमृद्धा रूपसमृद्धा सा रूपसमृद्धेति रूपसमृद्धा स्यात् स्यात् सा सा स्यात् स्यात् सा सा स्यात् स्यात् सा हि सा सा हि वरो वरो हि वरः समृद्ध्यै समृद्ध्यै वरोवरः समृद्ध्यै समृद्धैतान्तागं समृद्धे समृद्धैता इति
इध्रं वृद्ध्यै तामुत्तरेणोत्तरेण तामुत्तरेण उत्तरेणाग्नि इध्रमुत्तरेणोत्तरेणाग्नि इध्रेणेत्युतरेण आग्नि इध्रं पर्याणि आग्नि इध्रं पर्याणीय पर्याणीयाग्नि इध्रमाग्नि इध्रं पर्याणीय अग्नि इध्रमित्याग्नि इध्रम् इध्रमित्याग्नि इध्रं पर्याणीयाः वणीयस्याः वणीयस्य पर्याणीय पर्याणीयाः वणीयस्य पर्याणीयेति परियाणीयाः वणीयस्यान्तेऽन्त आह वणीयस्याः वणीयस्यान्ते वणीयस्येत्याह वणीयस्य अन्ते द्रोणकलशं द्रोणकलशमन्तेऽन्ते द्रोणकलशं द्रोणकलशमभावत् द्रोणकलशं द्रोणकलशमभावत् द्रोणकलशमिति द्रोणकलशम् अवघ्रापयेत् घ्रायेदवावघ्रापयेत् घ्रापयेदाघ्रापयेत् घ्रापयेदा जिघ्र जिघ्रा जिघ्रा कलशं कलशं जिघ्र जिघ्र कलशं कलशं महि महि कलशं कलशं महि मह्युरुधारो रुधारा महि मह्युरुधारा पयस्वदीपयस्वच्युरुधारो रुधारापयस्वती उरुधारेत्युरुधारा पयस्वत्या त्वा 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 विशन्तु विशन्तु त्वा विशन्तु विशन्त्विन्दव इन्दवो विशन्तु विशन्त्विन्दवः इन्दवः समुद्रगं समुद्रमिन्दव इन्दवः समुद्रमिवेव समुद्रगं समुद्रमिव सिन्धवः सिन्धव इवेव सिन्धवः सिन्धवः सा सिन्धवः सिन्धवः सा मा सहस्रे सहस्रे मा सहस्रे सहस्र सहस्रे सहस्र भज भज प्रजया प्रजया भज भज प्रजया प्रजया पशुभिः पशुभिः प्रजया प्रजया पशुभिः प्रजयेति प्रजया सह सह पशुभिः पशुभिः सह पशुभिरिति पशुभिः सह पुनः पुनः सह पुनः पुनर्मा पुनः पुनर्मा मा विशतात् विशतादाविशतात् रयि रयिर्विशताद्विशताद्रयिः रयिरितीति रयिरिति प्रजया प्रजयेतीति प्रजया प्रजयैवैव प्रजया प्रजयैव प्रजयेति प्रजया वैनमेनमेवैवैनं पशुभिः पशुभिरेनमेनं पशुभिः पशुभिरय्या रय्या पशुभिः पशुभिरय्या पशुभिः रय्या सगं सगं रय्या रय्या समर्थयत्यर्धयति सगं समर्थयति अर्धयति प्रजावान् प्रजावान् अर्धयत्यर्धयति प्रजावान् प्रजावान् पशुमान् पशुमान् प्रजावान् प्रजावान् पशुमान् प्रजावानिति पशुमान् रयिमान् रयिमान् पशुमान् पशुमान् रयिमान् पशुमानिति पशुमान् रयिमान् भवति भवति रयिमान् रयिमान् भवति रयिमानिति रयिमान् भवति यो भवति भवति यः एवमेवं यो य एवं वेद वेदैवमेवं वेद वेदतया तया वेद वेदतया तया सह सह तया तया सह अग्नि इध्रमाग्नि इध्रगं सह सहाग्नि अग्नि इध्रं परेत्य परेत्याग्नि इध्रमाग्नि इध्रं परेत्याग्नि अग्नि इध्रमित्याग्नि परेत्य पुरस्तात् पुरस्तात् परेत्य परेत्य पुरस्तात् परेत्येति परायित्या पुरस्तात् प्रतीच्यां
प्रतीच्यां पुरस्तात् पुरस्तात् प्रतीच्यां प्रतीच्यां तिष्ठन्त्यां तिष्ठन्त्यां प्रतीच्यां प्रतीच्यां तिष्ठन्त्यां तिष्ठन्त्यां जुहुयात् जुहुयात् तिष्ठन्त्यां तिष्ठन्त्यां जुहुयात् जुहुयादुभो भाजुहुयात् जुहुयादुभा जिज्ञथुर्जिज्ञथुरुभो भाजिज्ञथुः जिज्ञथुर्नन जिज्ञथुर्जिज्ञथुर्न परा न परा पराजयेथे जयेथे परा पराजयेथे जयेथे न जयेथे जयेथे न जयेथे इति जयेथे न परा न परा पराजिज्ञे जिज्ञे परा पराजिज्ञे जिज्ञे कतरः कतरो जिज्ञे जिज्ञे कतरः कतरश्चन चन कतरः कतरश्चन चनैनो रेणोश्चन चनैनो ओहो येनोरित्येनोः चेन्द्र इन्द्रश्च च विष्णो विष्णो च विष्णो विष्णो यद्यद्विष्णो विष्णो यत् यदपस्पृधे विष्णो इति विष्णो यदपस्पृधेतामपस्पृधेतां यद्यदपस्पृधेताम् अपस्पृधेथान् त्रेधा त्रेधापस्पृधेथामपस्पृधेथान् त्रेधा त्रेधा सहस्रगं सहस्रं त्रेधा त्रेधा सहस्रं सहस्रं विवि सहस्रगं सहस्रं वि तत्तद्विविदते तदैरयेथामैरयेथां तत्तदैरयेथा यैरयेथामैरयेथामैरयेथामिति त्रेधा विभक्तं त्रेधा विभक्तमिति त्रेधा त्रेधा विभक्तं वै वै त्रेधा विभक्तं त्रेधा विभक्तं वै विभक्तमिति त्रेधा वै विभक्तं त्रिरात्रे त्रिरात्रे वै वै त्रिरात्रे त्रिरात्रे सहस्रगं सहस्रं त्रिरात्रे त्रिरात्रे सहस्रं त्रिरात्र इति त्रिरात्रे सहस्रगं सहस्रीगं सहस्रीगं सहस्रगं सहस्रगं सहस्रीमेवैव सहस्रीगं सहस्रीमेव एनामेनामेवैनां करोति करोत्येनामेनां करोति सहस्रस्य सहस्रस्य करोति करोति सहस्रस्य सहस्रस्यैवैव सहस्रस्य सहस्रस्यैव एवैनामेनामेवैनामेवैवैनां मात्रां मात्रामेनामेनां मात्रा करोति करोति मात्रां मात्रा करोति रूपाणि रूपाणि करोति करोति रूपाणि जुहोति जुहोति रूपाणि रूपाणि जुहोति रूपैर्जुहोति जुहोति रूपैरेवैव रूपैरेव नागं सगं समेनामेनागं सम् समर्थयत्यर्थयति सगं समर्थयति अर्धयति तस्यास्तस्या अर्धयत्यर्धयति तस्याः तस्योपोत्सायोपोत्साय तस्यास्तस्योपोत्साय पोत्थाय कर्णं कर्णमुपोत्थायोपोत्थाय कर्णम् उत्सायेत्युपा उत्साय कर्णं कर्णमा जपेज्जपेदा जपेदिड इडे जपेज्जपेदिडे रन्ते रन्त इड इडे रन्ते दिते दिते रन्ते रन्ते दिते सरस्वती सरस्वत्यदिते दिते सरस्वती सरस्वती प्रिये प्रिये सरस्वती सरस्वती प्रिये प्रेयसि प्रेयसि प्रिये प्रिये प्रेयसि प्रेयसि महि महि प्रेयसि प्रेयसि महि महि विश्रुति विश्रुति महि महि विश्रुति श्रुत्येतान्येतानि विश्रुति विश्रुत्येतानि श्रुतीति विश्रुति एतानि ते त एतान्येतानि ते अग्निये अग्निये ते अग्निये अग्निये नामानि नाम अन्यग्निये अग्निये नामानि नामानि सुकृतकं सुकृतं नामानि नामानि सुकृतं सुकृतं माम सुकृतकं सुकृतं मा सुकृतमिति मा सुकृतं देवेषु देवेषु माम देवेषु देवेषु ब्रूतात् ब्रूतात् देवेषु देवेषु ब्रूतात् ब्रूतादिति ब्रूतात् ब्रूतादिति देवेभ्यो देवेभ्य इति देवेभ्यः देवेभ्य एवैव देवेभ्यो देवेभ्य एव एनमै नमः आवेदयति वेदयत्यावेदयति वेदयत्यन्वनु वेदयति वेदयत्यनु मन्वेन मन्वन्वेनं देवा देवा एनमेनं देवाः बुध्यन्ते बुध्यन्ते देवा देवा बुध्यन्ते इति बुध्यन्ते सहस्रतम्या वै वै सहस्रतम्या सहस्रतम्या वै सहस्रतम्येति सहस्रतम्या वै यजमानो यजमानो वै वै यजमानो यजमानः सुवर्गकं सुवर्गं यजमानो यजमानः सुवर्गं सुवर्गं लोकं लोककं सुवर्गकं सुवर्गं लोकं सुवर्गमिति सुवहागं लोकमेत्येति लोकं लोकमेति सासैत्येति सा मेनकं सासैनं येनकं सुवर्गकं सुवर्गमेनमेनकं सुवर्गं सुवर्गं लोकं लोककं सुवर्गकं सुवर्गं लोकं सुवर्गमिति सुवहागं लोकं गमयति गमयति लोकं लोकं गमयति गमयति सा
సా గమయతి గమయతి సా మాసా సా మా సువర్గం సువర్గం మా సువర్గం సువర్గం లోకం లోకగం సువర్గం సువర్గం సువర్గమితి సువహాగం లోకం గమయ గమయ లోకం లోకం గమయేతీతి గమయ గమయేతి హేతి సువర్గం సువర్గమాహ సువర్గం స్వర్గమేవైవ సువర్గం సువర్గమితి సువహాగం సువర్గమేవైనమేవైనం లోకం లోకమేనమేనం లోకం లోకం గమయతి గమయతి లోకం లోకం గమయతి సా సా గమయతి గమయతి సా మాసా సా మా జ్యోతిష్మంతం జ్యోతిష్మంతం మా జ్యోతిష్మంతం జ్యోతిష్మంతం లోకం లోకం జ్యోతిష్మంతం జ్యోతిష్మంతం లోకం లోకం గమయ గమయ లోకం లోకం గమయ గమయేతి గమయ గమయేతి ఇత్యాహ హేతీత్యాహ సువర్గం సువర్గమాహ సువర్గం జ్యోతిష్మంతం ఆహ జ్యోతిష్మంతం జ్యోతిష్మంతమాహ జ్యోతిష్మంతం జ్యోతిష్మంతమేవైవ జ్యోతిష్మంతం జ్యోతిష్మంతమేవ ఏవైనమేనమేవైవైనం ఏనం గమయతి గమయత్యేనమేనం గమయతి గమయతి సా సా గమయతి గమయతి సా మాసా సా మా సర్వాన్ సర్వాన్ మా సర్వాన్ సర్వాన్ పుణ్యాన్ పుణ్యాన్ సర్వాన్ సర్వాన్ పుణ్యాన్ పుణ్యాన్ లోకాన్ లోకాన్ పుణ్యాన్ పుణ్యాన్ లోకాన్ లోకాన్ గమయ గమయ లోకాన్ లోకాన్ గమయ గమయేతీతి గమయ గమయేతి సర్వాన్ సర్వానాహ సర్వాన్ సర్వానేవైవ సర్వాన్ సర్వానేవ ఏవైనమేనమేవైవైనం పుణ్యాన్ పుణ్యానేనమేనం పుణ్యాన్ పుణ్యాన్ లోకాన్ లోకాన్ పుణ్యాన్ పుణ్యాన్ లోకాన్ లోకాన్ గమయతి గమయతి లోకాన్ లోకాన్ గమయతి గమయతి సా సా గమయతి గమయతి సా మాసా సా మా ప్రతిష్టాం ప్రతిష్టాం మా ప్రతిష్టాం గమయ గమయ ప్రతిష్టాం ప్రతిష్టాం గమయ ప్రతిష్ఠేతి ప్రతిష్టామితి ప్రతిష్టాం గమయ ప్రజయా ప్రజయా గమయ గమయ ప్రజయా ప్రజయా పశుభిః పశుభిః ప్రజయా ప్రజయా పశుభిః ప్రజయేతి ప్రాజయా సహ సహ పశుభిః పశుభిః సహ ధీరితి వాసోభిః సహ పునః పునః సహ సహ పునః మా పునః పునర్మా మా విశదాద్విశదాదావిశదాత్ శతాద్రయీరయర్పిశతాద్విశతాద్రయిః రయిరితి రయి రయిరితి ప్రజయా ప్రజయేతి
విషా భూత భూతావిష ఆవిష విషావిష విషమావిష విషమా మా సహస్రకం సహస్రం మా సహస్రం సహస్రమితేతి సహస్రకం సహస్రమితే ఇత్యేకామే కామితే ఇత్యేకాం ఓం శ్రేయోపసీయ ఆయత్ సంభూతం భూతం చిత్రః కేతుః ప్రభానాభాన్ సంభాన్ జ్యోతిష్మాగస్తేజస్వానాదవగ్యస్తపన్నభితపన్నే రోచనో రోచమాన శోభన శోభమాన కళ్యాణ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును సూసకాల పేరంటాండ్లు శోభాన పాడరో సూసకాల పేరంటాండ్లు శోభాన
प्रतिगृह्णाति ॐ प्रतिगृह्णाति तां प्रतिगृह्णाति प्रतिगृह्णाति तां प्रतिगृह्णातीति तां प्रतिगृह्णाति प्रति प्रतितां तां प्रति गृह्णीयात् गृह्णीयात् प्रतिगृह्णीयात् गृह्णीयादेकैका गृह्णीयादेका एका अस्यस्यैकासि असिननास्यसि न सहस्रगं सहस्रं न सहस्रम् सहस्रमेकामेकागं सहस्रगं सहस्रमेका एका अन्त्वा त्वैकामेका अन्त्वा त्वा भूतां भूतां त्वा भूतां प्रति प्रतिभूतां भूतां प्रति प्रतिगृह्णामि गृह्णामि प्रति प्रतिगृह्णामि गृह्णामि न गृह्णामि गृह्णामि न सहस्रगं सहस्रं सहस्रं सहस्रमेकैका सहस्रगं सहस्रमेका एका मामैकैका मा भूता भूता मा भूता भूता विष विषा भूता भूता विषा विष विषा विषा विष मा विष विष मा सहस्रगं सहस्रं मा सहस्रं सहस्रमिति सहस्रगं सहस्रमिति इत्येकामेकामिति इत्येकाम् एकां त्वा त्वैकामेका त्वा त्वा भूतां भूतां त्वा भूतां प्रति प्रतिभूतां भूतां प्रति प्रतिगृह्णाति गृह्णाति प्रति प्रतिगृह्णाति गृह्णाति न गृह्णाति गृह्णाति न सहस्रगं सहस्रं न सहस्रं सहस्रं योज सहस्रगं सहस्रं यः एवमेवं योज एवं वेद वेदैवमेवं वेद ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तमे शीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा